नमो नमः। वयं काव्यद्वारेण संस्कृतस्य अध्ययनं कुर्वन्तः स्मः। अद्य प्रायः पञ्चमः श्लोकः इति मन्ये। पञ्चमः वा उत चतुर्थः वा? एकवारं पूर्वतनं श्लोकं स्मृत्वा अग्रे गन्तुं प्रयत्नं कुर्मः। लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासादयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत्। सः पूर्वमेव निश्चितवान् अस्ति यदेवमेव भवति एवं न भवति इति कारणेन तस्य चित्तं परिवर्तयितुं न शक्यते इत्यस्मिन् अर्थे अत्र कविना उक्तमस्ति। अत्र पुनः चिन्तनीयः, यथा पूर्वमुक्तं कवेः आशयः मूर्खजनाः न शृण्वन्ति इति एकः एव। सामान्यतः मूर्खाः शीघ्रतया न अङ्गीकुर्वन्ति विषयान्। तेन कारणेन तेन व्याजेन वा केचन जनाः बहु वादं कुर्वन्ति। कदा? कार्यकरणात् पूर्वं। तद् मास्तु इति विचिन्त्य अत्र कविः अस्मान् उद्दिश्य एवं कथयति। इदानीम् अग्रिमं श्लोकं गच्छामः। अस्मिन् अयं श्लोकः व्यालं बालमृणालतन्तुभिः असौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणीन् शिरीषकुसुमप्रान्तेन सन्नह्यते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेः ईहते नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः। श्लोकः दीर्घः अस्ति, अतः अहं स्थगयित्वा एकवारं पाठयामि। वयं सर्वेपि ततः उपविश्यैव श्रुत्वा पुनः वयम् अनुवर्तयामः, अनुकथयामश्च। व्यालं बालमृणालतन्तुभिरसौ रोद्धुं समुजृम्भते छेत्तुं वज्रमणिशिरीषकुसुमप्रान्तेन सन्नह्यते छेत्तुं वज्रमणिशिरीषकुसुमप्रान्तेन सन्नह्यते माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरीहते नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः। अत्र वयं विशिष्टं किमपि ज्ञातुं शक्नुमः। किं नाम तद्विशिष्टम्? अत्र 4 क्रियापदानि सन्ति। संस्कृतभाषायाम् 1, 2, 3, 4 अथवा 4 इति शब्दाः चतुष्टयाः सन्ति किल। तेषां सन्निवेशे, तेषां सन्दर्भे
पुनः अस्माभिः लिङ्गविषयाः अपि तत्र प्रविशन्ति। किं तत्र विशेषः नाम प्रथमं यद्भवति एकः इति शब्दः यः अस्ति सः पुल्लिङ्गे भवति। तर्हि स्त्रीलिङ्गे किं भवितुमर्हति नाम स्त्रीलिङ्गे तत् एका इति भवति। नपुंसकलिङ्गे तत् एकम् इति भवति। तथैव द्वितीयसंख्या या वर्तते तस्यापि तथैव। द्वितीया संख्या कथं भवति नाम एकं क्षणम् अहं किञ्चित् शेर् कर्तुम् इच्छामि। यः कोऽपि इच्छति सर्वपि तथैव लेखितुमपि अर्हन्ति, तत्र बाधा नास्ति। महोदय श्रूयते किल? महोदय श्रूयते। गवर्नमेंट श्रूयते। किमस्ति अत्र? तत्र एतदेव स्क्रीन् आगतं किल? मम स्क्रीन् कथम् अत्र शेर् करणं? तत्र प्रेजेंट नौ इति भवति महोदय। अतः तदेव एकवारं प्रेस् करोति चेत् कृतवान्, परन्तु तत्र एण्टैर् स्क्रीन् वा नो चेत् अप्लिकेशन् एकं विण्डो वा शेर् कर्तुं शक्यते। एकं विण्डो केवलम् एतत् किं दृश्यते वा इदानीं किमपि? न महोदय, एकम् इति किमपि लिखितमस्ति मया। तत् पीपीटी मध्ये अस्ति वा नो चेत् ब्लाक् बोर्ड् वा किं? नैव वर्ड् मध्ये एव अस्ति, तत् शक्यते वा? प्रेजेंट नौ इति उक्त्वा तद् विण्डो वर्ड् इति सेलेक्ट् करणीयम्। अस्तु, एकं क्षणम्। इदानीम् आगतं वा? आमां महोदय, आगतं वा? अस्तु, इदानीम् अत्र पश्यामः एकः इति शब्दः अस्ति अत्र। एषः शब्दः पुल्लिङ्गशब्दः। एकः बालकः इति वक्तुं शक्यते। एका कथा अस्ति अथवा एका बालिका अस्ति, किमपि तथा। एकं पुस्तकं तथा वक्तुं शक्यते। तथैव पुल्लिङ्गे द्वौ बालकौ, द्वौ इत्युक्ते पुल्लिङ्गे तद् नित्यद्विवचनशब्दः। तथैव स्त्रीलिङ्गे द्वे इति भवति, नपुंसकलिङ्गे अपि द्वे इत्येव भवति। तर्हि त्रीणि इति शब्दस्य कः भवति शब्दः इत्युक्ते त्रयः पुत्राः, त्रयः स्यूताः, मम समीपं त्रयः स्यूताः सन्ति, तथा त्रयः इति शब्दः पुल्लिङ्गेन सङ्गच्छते। तथैव अत्र तिस्रः इति शब्दः भवति। तर्हि नपुंसकलिङ्गे किं भवति नाम त्रीणि इति भवति। तर्हि चतुर्थसंख्या वक्तव्या चेत् किं कर्तव्यं? चतुर्थीं संख्यां वक्तव्यं चेत् चत्वारः रसाः। तथैव अत्र चतस्रः इति स्त्रीलिङ्गे चत्वारि। परन्तु पञ्चतः अग्रे सर्वेषामपि पञ्च इत्येव भवति। पञ्च पञ्च पञ्च, पञ्चाङ्गानि, पञ्च अङ्गानि, पञ्च उपचाराः, पञ्चोपचाराः,
पञ्चातः अग्रे सर्वमपि एवमेव चलति, तत्र बाधा नास्ति। अतः अस्मिन् वाक्ये कति क्रियापदानि सन्ति नाम 4 क्रियापदानि सन्ति। तानि कानि इति चिन्तयामश्चेत् तानि श्लोकः अस्ति वा? श्लोकः भवति इदानीं। श्लोके प्रथमं वाक्यं वदति। किमस्ति प्रथमे वाक्ये किमस्ति? व्यालं बालमृणाल तन्तुभिः। श्लोकः तत्र प्रथमश्लोके बालमृणालेन तन्तुभिः यः रोद्धुं सन्नह्यते इति अस्ति। सत्यं किल? तत् प्रथमं सन्नह्यते इति प्रथमं क्रियापदं। द्वितीयं नाम छेत्तुं वज्रमणीन् शिरीषकुसुमप्रान्तेन प्रथमं समुज्जृम्भते इति अस्ति। द्वितीयं नाम सन्नह्यति इति अस्ति। तृतीयं नाम ईहते इति शब्दः अस्ति। चतुर्थे इच्छति अथवा वाञ्छति इति शब्दः अस्ति। विशेषं नाम चिन्तनीयः अस्माभिः। विशेषो नाम अत्र एकस्मिन्नेव वाक्ये 4 क्रियापदानि उपयुक्तानि सन्ति। वयं जानीमः शब्देषु अथवा वाक्येषु संस्कृतभाषायाम् अथवा सामान्यतः कस्यामपि वा भाषायां नामपदानि भवन्ति। द्वितीयं नाम क्रियापदं भवति। तृतीयं नाम विशेषणशब्दाः अपि क्वचित् भवन्ति। अतः अत्र 4 सन्ति क्रियापदानि। तानि कानि इत्यत्र एते एव विशेषाः। एकं क्षणं किमपि व्यत्यासः अभवत्। दृश्यते वा? व्यालं बालमृणालतन्तुविरसौ रोद्धुं समुज्जृम्भते इति। अत्र नामपदं कुत्र अस्ति इति प्रश्नकरणे अत्र यः इत्यस्ति किल? यः इति शब्दः अत्र नामपदं। संस्कृतभाषायाः इदमेव विशेषः, अयमेव विशेषः यत् क्रमः कोऽपि वा भवतु, वाक्यस्य क्रमः अथवा शब्दानां क्रमः कथमपि वा भवतु। रामः वनं गच्छति, तथैव वनं गच्छति रामः, तथैव गच्छति रामः वनं, वनं रामः गच्छति। अन्यः कोऽपि अस्ति वा? प्रयोगः कर्तुं शक्यते इति। गच्छति वनं रामः। सर्वेषामपि अर्थः समानः एव। तत् कथं शक्यते इति प्रश्नकरणे वयं जानीमः गच्छति इति क्रियापदं। यथा मया पूर्वमेव उक्तं, संस्कृतभाषायां क्रियापदस्य यथा कन्नडभाषायां तथा लिङ्गज्ञानम् अथवा लिङ्गचिन्तनं नास्ति। गच्छति इत्यत्र कन्नडभाषायां कः का किम् इति वक्तव्यं। गच्छति इति वदामः, अर्थयेनो इति केचन पृच्छन्ति। गच्छति ಅಂದ್ರೆ ಹೋಗುತ್ತಾನೆ इति कथयन्ति। किमर्थं? वाहनं गच्छति इत्यत्र संस्कृतभाषायां वाहन ಹೋಗುತ್ತಾನೆ ಅಂತನ इति केचन कथयेयुः। तत् न। गच्छति इत्यत्र तत्र शब्दत्रयमपि भवितुमर्हति, वाक्यत्रयमपि भवितुमर्हति। ಅವನು ಹೋಗುತ್ತಾನೆ, ಅವಳು ಹೋಗುತ್ತಾಳೆ ಅಥವಾ ಅದು ಹೋಗುತ್ತದೆ। अतः रामः गच्छति इत्यत्र रामनु ಹೋಗುತ್ತಾನೆ इत्येव अर्थः।
वनम् इत्युक्ते तत्र वनशब्दस्य विशेषः। अस्यैव अन्यम् उदाहरणं स्वीकुर्मः। रामः लक्ष्मणं पश्यति। एवमेव अन्यानि अपि वाक्यानि वक्तुं शक्यते। लक्ष्मणं पश्यति रामः, लक्ष्मणं रामः पश्यति, लक्ष्मणं रामः पश्यति रामः लक्ष्मणं, लक्ष्मणं रामः पश्यति, पश्यति लक्ष्मणं रामः। यस्य कस्यापि वा वाक्यस्य एक एव अर्थः यत् रामः एव पश्यति लक्ष्मणम् इति। तर्हि कथम् इति प्रश्नः। वयं जानीमः लक्ष्मणः इति यः शब्दः अस्ति सः पुल्लिङ्गे प्रथमाविभक्तौ भवति, परन्तु अत्र तस्य प्रयोगः लक्ष्मणम् इति कथितमस्ति। रामः इति यः शब्दः अस्ति सः पुल्लिङ्गे अस्ति, सः प्रथमाविभक्तौ अस्ति नाम तस्य कर्तृत्वं भवति, सः एव कर्ता, सः कार्यं करोति। किं कार्यं करोति इत्यत्र क्रियापदं वदति यत् सः पश्यति। तर्हि रामः पश्यति, किं कर्म तत्र, कर्म नाम पश्यति प्रश्नः तत्र नास्ति, परन्तु किं पश्यति, कं पश्यति, कां पश्यति इति भवति चेत् सः लक्ष्मणं पश्यति। कन्नडभाषायां तु अस्य अवगमनं बहु सुकरं, बहु सुलभमपि। ऊ अन्नु इन्दागे इगे ओस्कर दशे इन्दाज पञ्च अल्लि ये एलै इति कथयामः। आङ्ग्लभाषायाम् अस्यैव पुनः कष्टम्। अतः अस्माकं चित्तम् आङ्ग्लभाषास्वरूपेण भाषायाः, संस्कृतभाषायाः, अस्माकं भारतीयभाषाणां वा अध्ययनं मास्तु। किमर्थं तथा? एतद्वाक्यं पश्यन्तु। रामः लक्ष्मणं पश्यति इत्यस्य आङ्ग्लभाषायां किं भवति? राम सीस् लक्ष्मण। तत्र लक्ष्मण तथा राम उभयोरपि स्थानं परिवर्तयन्तु। तदा किं भवति? लक्ष्मण सीस् राम इति भवति। अर्थः व्यत्यस्तः एव अभूत्। तर्हि किमर्थं तथा इति प्रश्नकरणे एतद्वाक्यं पश्यामः। वनं गच्छति रामः। अत्र वनगमनं कः करोति नाम रामः एव करोति। रामः एव वनं गच्छति। अर्थव्यत्यासः नास्ति। यद्यपि तस्य स्थानपल्लटः जातः अस्ति तथापि तत्र समस्या नास्ति। परन्तु आङ्ग्लभाषायां किमस्ति? यत् यः शब्दः क्रियापदस्य अनन्तरं भवति, क्रियापदस्य अनन्तरं भवति, तस्य कर्मत्वं भवति। सर्वदा पश्यतु, आङ्ग्लभाषायां यत्किमपि वा वाक्यं शृणोतु। ही saw a boy. He saw a boy नाम सः कोऽपि बालकं दृष्टवान्, सः बालकं दृष्टवान् इति अर्थः तत्र। See a boy, saw a boy, ए इत्युक्ते तत्र वचनसम्बद्धः। अतः अत्र चिन्तनीयः अस्माभिः, संस्कृतभाषायां शब्दस्य स्थानस्य सम्बन्धः नास्ति। सः यत्र कुत्रापि वा भवतु, अस्माकं तत्र चित्तं न चलति, न गच्छति, न चिन्ता अस्ति अस्माकम्। अन्वेष्टव्यः कुत्र अस्ति शब्दः इति। तर्हि अत्र कुत्र अस्ति इत्युक्ते सः कथयति कविः यः इति अन्तिमवाक्ये तस्य शब्दः भवति। किमस्ति श्लोकः? श्लोकं पश्यामः पुनः। श्लोके किमस्ति? श्लोकः भवतु। व्यालं बालमृणालतन्तुभिः असौ रोद्धुं समुजृम्भते। गणेश महोदय श्लोकं प्रदर्शयतु। यः यो असौ यः जनः किं करोति? सः व्यालं बालमृणालतन्तुभिः रोद्धुं समुजृम्भते इत्युक्ते यः पुरुषः, यः तादृशः जनः व्यालं, व्यालम् इत्यस्य अर्थः गजः इति। गजः नाम पूर्ण सन्नद्धः, पूर्णतया समृद्धः,
पूर्णतया शरीरे यस्य शक्तिरस्ति तादृशं गजं वयं व्यालः इति कथयामः। व्यालं बालमृणालतन्तुभिः, व्यालमित्युक्ते द्वितीयाविभक्तिः इत्युक्ते अर्थः कः इति वयं जानीमः एव। किमस्ति शब्दे तत्र? श्रूयते वा? आं महोदय श्रूयते। परन्तु भवतः स्क्रीन् आगतम्। अस्तु, इदानीं तत्र व्यालं नाम द्वितीयाविभक्तिः। व्यालं कन्नडभाषायां किं भवति? आनयन्नु इत्यर्थः भवति। गजं बालमृणालतन्तुभिः, बाल नाम लघु वयस्क, मृणाल नाम वयं सर्वेपि जानीमः कमलं, तन्तुः नाम रज्जुः। तत् समीचीनः शब्दः भवति कन्नडभाषायां तन्ति, तन्तु शब्देन तन्ति। तन्तु नाम कट्टुवन्तः ಒಂದು ಹಗ್ಗ। तर्हि केन वा इयं रज्जुः कृता नाम बालमृणालतन्तुभिः। बालमृणाल इत्युक्ते कमलद देटु इति कथयामः। तेन यदि मदगजम् एकं रोद्धुं प्रयत्नं करोति, महान् उत्साहेन उज्जृम्भते चेत्, उज्जृम्भते नाम अहम् एकं गजं मृणालतन्तुभिः, बालमृणालतन्तुभिः तस्य बन्धनं करोमि इति यः कोऽपि वदति चेत् प्रथमं वाक्यं। द्वितीयं वज्रमणिं, वज्रमस्ति वयं सर्वेपि जानीमः, अत्यन्तं कठिनं भवति तद्वज्रं। तद् वज्रमणिं यः कोऽपि भेत्तुं नाम तस्य भेदं कर्तुं, तद् किं तस्य पुडि कर्तुं कन्नडभाषायां कथयामः किल, पुडि इति। केन इत्युक्ते शिरीषकुसुममिति भवति। शिरीषकुसुमस्य प्रान्तम्, अत्र प्रान्तशब्दस्य अर्थः अस्ति तस्य मुखेन नाम यद् भवति किल तस्य शिखरं, तस्य तुदि, तेन यः कोऽपि अहं वज्रमणेः भेदनम् एतेन मृदुना शिरीषकुसुमस्य अग्रभागेन कर्तुम् इच्छामि, तत् कर्तुं सन्नाहं करोमि, प्रयत्नं करोमि इति यः कोऽपि कथयति चेत् द्वितीयः विचारः। तृतीयः कः अस्ति? माधुर्यं मधुबिन्दुना रचयितुं। मधुबिन्दुः नाम वयं सर्वेपि जानीमः, अत्यन्तं रुचिरं भवति तत्। इदानीं डयाबिटिस् कारणेन बहुधा बहवः जनाः नैव इति कथयन्ति, परन्तु सामान्यतः मधुरं नाम सर्वेभ्यः अपि इष्टमेव। अतः मधुरं मधुबिन्दुना रचयितुं, मधुरं मधुबिन्दुः नाम तस्य बिन्दुभिः मधुं रचयितुं यः कोऽपि इच्छति चेत् सः क्षाराम्बुधेः, अम्बुधिः नाम सागरः, सागरात् यः कोऽपि अहं मधुबिन्दुभिः माधुर्यं स्वीकर्तुम् इच्छामि। कस्मात्? लवणसागरात् अहं मधुबिन्दुम् आरचयामि इति यः कोऽपि कथयति चेत् तत् कथं भवति इत्युक्ते, यः बलात् किम्, अत्र श्लोकं कृपया प्रदर्शयतु। मम पुस्तके अन्यः श्लोकः अस्ति, एकं क्षणम्, अहमेव प्रयत्नं करिष्यामि। नेतुं वाञ्छति यः खलान् पति सतां सूक्तैर्सुधास्यन्दिभिः इत्यत्र पुनः अत्र यः इति चिन्तनीयः, यः सतां सज्जनानाम् इत्यर्थः। पथि इत्युक्ते मार्गे, सतां सूक्तैः सुधास्यन्धिभिः, सतां सूक्तैः सज्जनानां सुधायां स्यन्दति नाम तोट्टिक्किसुवुदु इति कन्नडभाषायां।
सज्जनानां भाषायां सर्वदा मधुराणि वाक्यानि एव भवन्ति। अतः कश्चन कविः वदति प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः। प्रियवाक्यस्य प्रदानेन सर्वेपि जन्तवः अत्यन्ततया तुष्यन्ति, सन्तोषम् अनुभवन्ति। तस्मात् प्रियवाक्यमेव वक्तव्यम्। वचने नास्ति किल दरिद्रता, वचने का दरिद्रता? संस्कृतभाषायां विशेषः अस्ति, संस्कृतभाषायां निन्दात्मकशब्दाः बहु विरलाः। यदि वा तथा निन्दनगणित अङ्घो इति कश्चन शब्दः, नो चेत् दास्याः पुत्रः, तावदेव। तत्र बालभाषा नास्ति एव। बालभाषा नाम कन्नडभाषायां वयं पश्यामः किल, एतस्य पुत्रः तस्याः पुत्रः एवं, कಳ್ಳ ನನ್ನ ಮಗ, ಸುಳ್ಳ ನನ್ನ ಮಗ, ಛತ್ರಿ ನನ್ನ ಮಗ इति सर्वेपि स्वपुत्रमेव तथा निन्दन्ति सर्वे। तस्य स्थाने संस्कृतभाषायां कथमस्ति नाम अत्यन्ततया निन्दात्मकशब्दः नाम दास्याः पुत्रः, तावदेव। अतः अत्र सतां सुधास्यन्धिभिः सूक्तैः खलान् नाम दुष्टान् पथि नेतुं वाञ्छति। सः दुष्टान् सद्वाक्यैरेव भवान् एवं करोतु इति कर्तुम् उद्युक्तः यदि भवति तद् व्यर्थमेव, यथा पूर्वं यथा उक्तं तथा। इत्यत्र महान् अस्ति गजः, गणेशः इति कश्चन गजः अस्माकं मृगालये अस्ति, मैसूरुनगरस्थविद्यालये अस्ति। गणेश इति आसीत्, अहं न जाने, 15 वर्षेभ्यः पूर्वम् अहं तत्र गतवान् आसं तदा। सः पूर्णतया अस्ति। सः अभिमन्युः अग्रे आगच्छति कदाचित्, पूर्वं भीष्मः आसीत्, अर्जुनः अपि आसीत्, इदानीम् अभिमन्युः स्यात्। तादृशानां महागजानां किं बन्धनं बहु अल्पसारैः एतैः शक्यते वा इत्युक्ते नैव, न शक्यते। मृणालतन्तुभिः कर्तुं न शक्यते। वज्रमणिमपि शिरीषकुसुमाग्रेण छेत्तुं भेत्तुं न शक्यते एव। सागरस्य जलात् मधुबिन्दुभिः, सागरस्य जलस्य मधुवत् बिन्दुभिः अहं माधुर्यं रचयामि इति यः कोऽपि कथयति चेत् तद् अशक्यमेव। तथैव मूर्खजनान् अथवा खलजनान्, दुष्टान् जनान् सज्जनानां सुधायुक्तवाणीभिः वचनैश्च सन्मार्गे नेतुम् अत्यन्तं कष्टम् इति कथयितुम् अत्र कविः कथं कथयति नाम, कथं वदति नाम, यः खलान् इति अन्तिमशब्दं वाञ्छति इत्यस्मिन् अर्थे यावनु ಹೀಗೆಲ್ಲ ಯೋಚನೆ ಮಾಡುತ್ತಾನೋ ಅವನೂ ಹೀಗೆಯೇ इत्यस्मिन् अर्थे अत्र कथयति। श्लोकः किञ्चिदिव काम्प्लेक्स् अस्ति इति भाति, परन्तु उदाहरणसहितम् इति चिन्तयामश्चेत् पुनः चिन्तयतु नाम कथं नाम, एकः उन्नतः अस्ति नारिकेलवृक्षः, संस्कृतभाषायां वृक्षः तत्र किमिति पुल्लिङ्गशब्दः। यदि नारिकेलः इति उच्यते चेत् वृक्षविशेषः, यदि नारिकेलम् इति उच्यते तद् फलविशेषः, फलं नपुंसकलिङ्गः। नारिकेलवृक्षः महान् अस्ति, उन्नतः अस्ति। अहम् एकमेव पदेन, एकेनैव पदेन तद् आरुहामि इति कोऽपि कथयति चेत् तत् शक्यं वा? तद् अशक्यमेव। यः तथा कथयति सः अलीकमेव कथयति इति यथा वक्तुं शक्नुमः। कश्चन आम्रवृक्षः अस्ति इति चिन्तयामः। आम्रवृक्षः अस्ति किल, अत्र अहम् एवं करिष्यामि, अद्य विशिष्टं किमपि स्थापयिष्यामि, श्वः आरभ्य एतस्मिन् पनसफलं भवतु तथा यत्नं करिष्यामि इति यः कोऽपि वदति चेत् तत् शक्यं वा? पनसं नाम हलसु, नैव तद् न शक्यते। तथैव शिरीषकुसुममस्ति,
तस्य कुसुमस्य अग्रेण अहं तत् वज्रमणिं भेत्तुं छेत्तुं प्रयत्नं करिष्यामि इति यः कोऽपि वदति चेत् तद् न शक्यते। कुतः? यथा खलान् सज्जनानां सूक्ष्मैः सूक्तैः सुधां यः सर्वदा स्यन्दते तादृशैः वचनैः खलाः यथा न किं पथि नागच्छन्ति, यथा मार्गे नागच्छन्ति, तथा तादृशः एव जनाः एवं कथयन्ति। किमिति? अहं गजमेकं बद्धवान् केन? मृणालतन्तुभिः इति तत्र कथनम् इति। अतः कन्नडभाषायां काचित् लौकिकगाथा वर्तते। किमिति? अट्टक्के हारदवनु बेट्ट ಏರುವನೇ इति। अट्ट ಏರದವನು ಬೆಟ್ಟಕ್ಕೆ ಬೆಟ್ಟವನ್ನು ಏರುವನೇ इति। एवं करिष्यामि, अहम् एवं कर्तुं शक्नोमि इति कथयति, परन्तु किमपि कर्तुं न शक्नोति सः। यः कोऽपि तथा वदति चेत् सः एवं यः अपथे वर्तते, यः कुपथे वर्तते, तस्य कृते अहं सूक्तं वचनम् उक्त्वा तस्य परिहारं करिष्यामि इति वचनस्य वचनेन साकं सङ्गच्छते इति अत्र कथनम्। इत्युक्ते दुष्टजनाः सामान्यतया शिष्टैः वाक्यैः शिष्टैः शब्दैः स्वमार्गं न त्यजन्ति। तेभ्यः यद् कर्तव्यं यद् वक्तव्यं तेभ्यः तथैव तेषां कृते तैः साकं व्यवहारः कर्तव्यः। उदाहरणार्थम् आरक्षकः अस्ति, सः चोरं गृह्णाति, चोरं गृहीत्वा पृच्छति, किं भोः चौर्यं कृतवान् वा इति एवं मृदु मधुर भाषया पृच्छति चेत् सः निम्गे ಎಷ್ಟು ಕೊಡ್ಲಿ ಸಾರ್, भवते कति ददामि भोः इति सः पृच्छत्येव। तस्य कृते किं कर्तव्यं? किं भोः किमर्थमेवं चौर्यं करोति वा इति नैव भोः त्यजतु माम्, अहं न पुनः न कदापि करिष्यामि इति कथयति। कुतः? सः खलः अस्ति, सः दुष्टः अस्ति। इदानीं प्रश्नः उद्भवति, भवान् इदमिदानीमेव कथितवान् प्रियवाक्यप्रदानेन सर्वे जन्तवः तुष्यन्ति इति। यदि अयं प्रश्नः आगतश्चेत् अस्माकं मुखे स्मितं तु भवत्येव, स्मैल् भवत्येव। इत्यत्र सामान्यतया जन्तवः अपि तेषां मनसि काठिन्यं नास्ति। काठिन्यं नाम अस्मासु यथा वर्तते, यथा वदामः, विशेषतया अस्माकं प्राणिनः, अस्माकं नाम गृहप्राणिनः, सिंहस्य विषये तथा न वक्तव्यं, भोः सिंहः एवमत्र आगच्छतु इति न कथनीयम्। परन्तु सामान्यतः गो अस्ति, अस्माकं गृहे वृषभः भवति, धेनुः भवति, तेषां विषये अस्माकं व्यवहारः कथं भवितुमर्हति? ते खलाः न सन्ति किल। अतः एव उक्तः दुष्टानां सदा सर्वदा चित्तं कथं चलति नाम एवमेव सत्कार्ये तेषाम् इच्छा न भवत्येव। अतः अस्माभिः तादृशाः प्रयत्नाः न करणीयाः, अस्माकं कर्म करणीयम् इत्येव तत्र विचारः। अवगतः श्लोकः इति मन्ये। अवगतो वा? महोदय। शिरीषपुष्पं नाम किम् इत्युक्ते तदेकं पुष्पम् अहम् अद्य तद् श्वः अग्रिमकक्षायां तद् यदि शक्यते चेत् तत् स्वीकृत्य भवते दर्शयिष्यामि। अभिज्ञानशाकुन्तलनाटके शिरीषपुष्पं शकुन्तला धरते, सा स्वकेशे तत्सर्वमपि धरते इति तत्र विचारः अस्ति। अतः शिरीषकुसुम इति तत्र उल्लेखः दृश्यते। शिरीष इति किञ्चन सुन्दरं पुष्पम् इति इदानीं जानातु। अग्रिमकक्षायाम् अहं पुनः भवते सूचयिष्यामि किं भवेत् इति। अथवा इदानीम् अग्रिमं श्लोकं प्रविशामः। अग्रिमः श्लोकः अस्ति
अहमेव कृतवान् वा? महोदय भवान् प्रति करोतु श्लोकम्। अस्तु महोदय, करिष्यामि। अस्तु, अग्रिमः श्लोकः अस्ति, सप्तमः श्लोकः। स्वायत्तमेकान्तहितं विधात्रा विनिर्मितं छादनमज्ञतायाः विशेषतः सर्वविदां समाजे विभूषणं मौनमपण्डितानाम्। हाँ, स्वायत्तम् अस्तु, स्वायत्तम् अहम् एकवारं पाठयिष्यामि, पुनः वयं सर्वेपि तद् एकवारं कथयामः, वदामः। स्वायत्तम् स्वायत्तमेकान्तहितं विधात्रा विधात्रा विनिर्मितं छादनमज्ञतायाः विनिर्मितं छादनमज्ञतायाः विशेषतः सर्वविदां समाजे विशेषतः सर्वविदां समाजे विभूषणं मौनम् अपण्डितानां विभूषणं मौनम् अपण्डितानाम्। अत्र अपण्डितः इत्यत्र सः मूर्खः इति अर्थे प्रयोगः दृश्यते, वर्तते, अस्ति। अपण्डितानां मौनं विभूषणं। यः कोऽपि सम्यक्तया न जानाति, सर्वे पण्डिताः भवितुं न अर्हन्ति इति अस्माकं चित्तमद्य। परन्तु पूर्वं बहवः अनेके पण्डिताः आसन् अस्माकं लोके। काचित् कथा अस्ति, तस्य भोजराजस्य आस्थाने कश्चन आसीत्। कथाम् उक्त्वा अद्य विरमामः, श्लोकम् अग्रिमकक्षायां स्वीकुर्मः। लघुकथा वर्तते, अथवा वयं तत्सर्वमपि श्रुतवन्तः इति मन्ये। गतकक्षायां वा आसीत् सः श्लोकः। भोजराजः उक्तवान्, भवान् तु किमिति वयति नाम वीवर्, यु वीव् क्लात्। यदि भवान् पद्यं कर्तुं न शक्नोति चेत् भवते अस्माकं प्रदेशे, अस्माकं नगरे प्रवेशः नास्ति, वासः अत्र कर्तुं न शक्नोति इति। यः कोऽपि यदि पद्यं जानन्ति चेत् कृपया अन्म्यूट् कृत्वा भवन्तः सूचयन्तु पद्यम्। अतः सः वदति, अहं प्रतिदिनं वयामि, तद् मम जीवितमस्ति, परन्तु कवनम् अहं न करोमि, अहं न लिखामि कवितां। परन्तु यदि भवान् कवितां लिखतु एव इति कथयति चेत्, इति वदति चेत्, अन्तिमा पङ्क्तिरस्ति, कवयामि वयामि यामि इति। सोऽपि सः कः, तस्य शब्दः कः इति न जाने, वयकः इति न भवति, परन्तु सः तत्र वीवर्, यः वयनं करोति सः कथयति, अहं तद् वक्तुं शक्नोमि महोदय? कृपया वदतु। काव्यं करोमि न हि चारुतरं करोमि, काव्यं करोमि यदि अहं चारुतरं न करोमि इति प्रथमं वदति। अहं चारुतरं काव्यं न करोमि, परन्तु अग्रे यत्नात् करोमि यदि चारुतरं करोमि। यदि चारुतरं करणीयं चेत् अहं बहु यत्नेन कर्तुं शक्नोमि, तत्र सन्देहः नास्ति। अहं न लिखामि सामान्यतः, यदि सम्यक्तया लेखनं चेत् अहम् अवश्यं लिखामि इति कथयति। तृतीया पङ्क्तिः,
भूपालमौलिमणिमण्डित पादपङ्कजं भूपाल भूपालमणिमण्डित पूज्यपाद हे भोजराजा कवयामि वयामि या। हाँ, हे भोजराजा भवतः किं पादे यदि कर्तव्यं चेत् अहं कवयामि वयामि यामि इति शब्दस्य उपयोगं करोति, शब्दानाम् उपयोगं करोति। तत्र विशेषः कः नाम सः प्रथमं किं वदति कवयामि। क इति अक्षरं त्यजति चेत् किं भवति वयामि इति भवति। तद् वकारमपि त्यजति चेत् तत्र यामि इति भवति। एतत् कथं सिद्ध्यति इत्युक्ते यदि सः सम्यक्तया चिन्तयति चेत् सः अवश्यं कर्तुं शक्नोति। तादृशाः शुद्धाः एव। धारवाडविश्वविद्यालये बृहत् एकं फलकमासीत्, तस्य तत्र एकं सुभाषितमासीत्। तदुक्त्वा अद्य विरमामः। अहम् एकवारं कथयिष्यामि, यदि अवकाशः अस्ति पुनः पश्यामः। तत्र आङ्ग्लभाषायामस्ति, तस्योपरि लिखितमासीत् अरेबियन् गाथा इति, एन् अरेबियन् सेयिङ्ग् इति। बहु क्लिष्टमस्ति इति चिन्तयामि, शृण्वन्तु कृपया। तत्र सः वदति, कोऽपि वा जनः वदति, तत्र गाथायाम् एवम् उक्तमस्ति, he who knows not and knows not, he knows not. He is innocent, teach him. He who knows not and knows not, he knows not, he is innocent, teach him. He who knows not and knows he knows not, he is also innocent, teach him. प्रथमं भिन्नमस्ति। He who knows not and knows not, he knows not, he is a fool, shun him, avoid him. He who knows not and knows he knows not, he is innocent, teach him. He who knows and knows not, he knows, he is asleep, wake him. Antima pantihi vadati, he who knows and knows he knows, he is wise, follow him iti. अतः अत्र अपण्डितः इत्यत्र सः किमपि न जानाति इत्यस्मिन् अर्थेऽपि भवितुमर्हति। द्वितीयं नाम सः पण्डितवत् भवितुम् इच्छति, वाञ्छति, अग्रे भवत्यपि। तावत्पर्यन्तं तस्य किं विभूषणं, तस्य भूषणं नाम किं, तस्य आभरणं नाम किम् इत्यत्र कविः वदति विभूषणं मौनं। केषाम्? अपण्डितानाम्। अहं सर्वदा मौने भवामि, अतः अहं पण्डितः इति नास्ति, अथवा अहम् अपण्डितः इति नास्मि। परन्तु ज्येष्ठानां पुरतः, श्रेष्ठानां पुरतः मौनवहनं, तेषां वचनं श्रवणमेव युक्तम् इति अत्र कवेः भावः। अग्रे किं भवति इति अग्रिमकक्षायां पश्यामः। अस्तु वा? समयः जातः। यदि यस्य कस्यापि वा अत्र सन्देहः अस्ति चेत् कृपया पृच्छन्तु। अहं यावत् शक्यं वदामि, नो चेत् कक्षायाः समाप्तिं कुर्मः। महोदय, अत्र वयं यदा वाक्यस्य एतद् दृष्टवन्तः कर्ता कर्म इति, तत्र यदि कर्ता पुनः कर्म अपि नपुंसकलिङ्गे भवति चेत् तदेव कर्तृपदं कर्मपदं नपुंसकलिङ्गे भवति चेत् प्रथमाविभक्ति द्वितीयाविभक्ति समानमेव खलु? सत्यं। तादृशः भवन्ति चेत् वाहनं वनं गच्छति, वाहनं वनं गच्छति। सत्यं वा? सत्यं सत्यं। कृष्णस्य यानं वनं गच्छति। तर्हि कुत्र गतवान् नाम वनं न गतवान् किल। अतः तत्र अस्माभिः ज्ञातव्यं कस्य प्रयोगः कस्मिन् सन्दर्भे उक्तमस्ति इति। अत्र अर्थज्ञानमपि आवश्यकमिति। अर्थग्रहणं किञ्चिदिव कष्टं भवति, तथापि अभ्यासेन तत् सिद्ध्यति। अस्तु वा? एकः प्रश्नः पृच्छतु भगिनि। तत्र व्यालं बालं मृणाल तस्मिन् श्लोके तत्र वज्रमणिम् इति एकवचने अस्ति वा, मणीन् इति बहुवचने अस्ति वा?
उभयत्रापि वर्तते वज्रमणीम् इत्यपि कथयितुं शक्यते कथम् इति प्रश्नकरणे इदानीम् एकां मालां रचयामः इति चिन्तयामः मालां नाम वज्रमणीनां मालाम् अस्तु वा यदि सः एकमपि मणिं सः प्रवेष्टुं न शक्नोति एकमणिमपि प्रवेष्टुं न शक्नोति सः मालारचनं करिष्यामि इति कथयति चेत् कथं भवति इति तत्र बहुवचनस्य प्रयुक्ते स्यात् नो चेत् एकं वा इति शक्यते पाठान्तरम् उभयत्रापि दृश्यते वज्रमणीं शिरीष इत्यपि वर्तते वज्रमणिं शिरीष इत्यपि वर्तते अस्तु वा अस्तु महोदय धन्यवादः अस्तु अग्रे यदि अन्यस्य यदि यस्य कस्यापि वा यस्याः कस्यापि वा संशीतिः संशयः नास्ति चेत् शान्तिमन्त्रं वक्तुं समयः आगतः इति मन्ये